अथैकसप्ततितमः सर्गः। सप्राङ्मुखो राजगृहादभिनिर्याय वीर्यवान् ततः सुदामान् द्युतिमान् सन्तीर्यावेक्ष्यताम् नदीम् ह्रादिनीम् दूरपाराम् च प्रत्यक्स्रोतस्तरङ्गिणीम् शतद्रुमतरच्छ्रीमान् नदीमिक्ष्वाकुनन्दनः ऐलधाने नदीम् तीर्त्वा प्राप्य चापरपर्वतान् शिलामाकुर्वतीम् तीर्त्वा आग्नेयम् शल्यकर्षणम् सत्यसन्धः शुचिर्भूत्वा प्रेक्षमाणः शिलावहाम् अभ्यगात्स महाशैलान् वनम् चैत्ररथम् प्रति सरस्वतीम् च गङ्गाम् च युग्मेन प्रतिपद्य च उत्तरान् वीरमत्स्यानाम् भारुण्डम् प्राविशद्वनम् वेगिनीम् च कुलिङ्गाख्याम् ह्रादिनीम् पर्वतावृताम् यमुनाम् प्राप्य सन्तीर्णो बलमाश्वासयत्तदा शीतीकृत्य तु गात्राणि क्लान्तानाश्वास्य वाजिनः तत्र स्नात्वा च पीत्वा च प्रायादादाय चोदकम् राजपुत्रो महारण्यमनभीक्ष्णोपसेवितम् भद्रो भद्रेण यानेन मारुतः खमिवात्यगात् भागीरथीम् दुष्प्रतराम् सोंशुधाने महानदीम् उपायाद्राघवस्तूर्णम् प्राग्वटे विश्रुते पुरे स गङ्गाम् प्राग्वटे तीर्त्वा समायात् कुटिकोष्टिकाम् सबलस्ताम् स तीर्त्वाथ समगाद्धर्मवर्धनम् तोरणम् दक्षिणार्धेन जम्बूप्रस्थम् समागमत् वरूथम् च ययौ रम्यम् ग्रामम् दशरथात्मजः तत्र रम्येव नेवासम् कृत्वा सौ प्राङ्मुखो ययौ उद्यानमुज्जिहानायाः प्रियकायत्र पादपाः सतांस्तु प्रियकान् प्राप्य शीघ्रानास्थाय वाजिनः अनुज्ञाप्याथ भरतो वाहिनीम् त्वरितो ययौ वासम् कृत्वा सर्वतीर्थे तीर्त्वा चोत्तानिकाम् नदीम् अन्या नदीश्च विविधैः पार्वतीयैस्तुरङ्गमैः हस्तिपृष्ठकमासाद्य कुटिकामप्यवर्तत ततारचलरव्याघ्रो लोहित्ये च कपीवतीम् एकसाले स्थाणुमतीम् विनते गोमतीम् नदीम् कलिङ्गनगरे चापि प्राप्य सालवनम् तदा भरतः क्षिप्रमागच्छत्सु परिश्रान्तवाहनः वनम् च समतीत्याशु शर्वर्यामरुणोदये अयोध्याम् मनुनाराज्ञा निर्मिताम् सददर्शः ताम् पुरीम् पुरुषव्याघ्रः सप्तरात्रोषितः पथि अयोध्यामग्रतो दृष्ट्वा सारथिम् चेदमब्रवीत् एषा नातिप्रतीता मे पुण्योद्याना यशस्विनी अयोध्या दृश्यते दूरात् सारथे पाण्डुमृत्तिका यज्विभिर्गुणसम्पन्नैर्ब्राह्मणैर्वेदपारगैः भूयिष्ठमृद्धैराकीर्णा राजर्षिवरपालिता अयोध्यायाम् पुरा शब्दः श्रूयते तुमुलो महान् समन्तान्नरनारीणाम् तमद्य न शृणोम्यहम् उद्यानानि हि सायाह्ने क्रीडित्वोपरतैर्नरैः समन्ताद्विप्रधावद्भ्यः प्रकाशन्ते ममान्यथा तान्यद्यानुरुदन्तीव परित्यक्तानि कामिभिः अरण्यभूतेव पुरी सारथे प्रतिभाति मा न ह्यत्र यानैर्दृश्यन्ते न गजैर्न च वाजिभिः निर्यान्तो वाभियान्तो वा नरमुख्या यथा पुरा उद्यानानि पुरा भान्ति मत्तप्रमुदितानि च जनानाम् रतिसंयोगेष्वत्यन्तगुणवन्ति च तान्येतान्यद्य पश्यामि निरानन्दानि सर्वशः स्रस्तपर्णैरनुपथम् विक्रोशद्भिरिवद्रुमैः नाद्यापि श्रूयते शब्दो मत्तानाम् मृगपक्षिणाम् सरक्ताम् मधुराम् वाणीम् कलम् व्याहरताम् बहु चन्दनागुरुसम्पृक्तो धूमसम्मूर्च्छितो मलः प्रभाति पवनः श्रीमान् किन्नु नाद्य यथा पुरा
भेरीमृदङ्गवीणानाम् कोणसङ्घट्टितः पुनः किमद्य शब्दो विरतः सदा दीनगतिः पुरा अनिष्टानि च पापानि पश्यामि विविधानि च निमित्तान्यमनोज्ञानि तेन सीदति मे मनः सर्वथा कुशलम् सूत दुर्लभम् मम बन्धुषु तथा ह्यसति सम्मोहे हृदयम् सीदतीव मे विषण्णः श्रान्तहृदयस्त्रस्तः संलुलितेन्द्रियः भरतः प्रविवेशाशु पुरीमिक्ष्वाकुपालिता द्वारेण वैजयन्तेन प्राविशच्छ्रान्तवाहनः द्वास्थैरुत्थाय विजयमुक्तस्तैः सहितो ययौ सत्त्वनेकाग्रहृदयो द्वास्थम् प्रत्यर्च्यतम् जनम् सूतमश्वपतेः क्लान्तमब्रवीत्तत्र राघवः किमहम् त्वरया नीतः कारणेन विना नघ अशुभाशङ्कि हृदयम् शीलम् च पततीव मे श्रुतानुयादृशाः पूर्वम् नृपतीनाम् विनाशने आकारांस्तानहम् सर्वाणिह पश्यामि सारथे सम्मार्जनविहीनानि परुषाण्युपलक्षये असंयतकवाटानि श्रीविहीनानि सर्वशः बलिकर्मविहीनानि धूपसम्मोदनेन च अनाशितकुटुम्बानि प्रभाहीनजनानि च अलक्ष्मीकानि पश्यामि कुटुम्बिभवनाम्यहम् अपेतमाल्यशोभानि असंवृष्टाजिराणि च देवागाराणि शून्यानि न भान्तीह यथा पुरा देवतार्चाः प्रविद्धाश्च यज्ञगोष्ठास्तथैव च माल्यापणेषु राजन्ते नाद्यपण्यानि वा तथा दृश्यन्ते वणिजोऽप्यद्य न यथा पूर्वमत्र वै ध्यानसंविघ्नहृदया नष्टव्यापारयन्त्रिताः देवायतनचैत्येषु दीनाः पक्षिमृगास्तथा मलिनम् चाश्रुपूर्णाक्षम् दीनम् ध्यानपरम् कृशम् सस्त्रीपुंसम् च पश्यामि जनमुत्कण्ठितम् पुरे इत्येवमुक्त्वा भरतः सूतम् तम् दीनमानसः तान्यरिष्टान्ययोध्यायाम् प्रेक्ष्य राजगृहम् ययौ ताम् शून्यशृङ्गाटकवेश्मरथ्याम् रजोरुणद्वारकवाटयन्त्राम् दृष्ट्वा पुरीमिन्द्रपुरी प्रकाशाम् दुःखेन सम्पूर्णतरो बभूव पश्यन्मनसो प्रियाणि यान्यन्यदानास्य पुरे बभूवुः अवाक्षिरादीनमना न हृष्टः पितुर्महात्मा प्रविवेशवेश्मा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 170तमः सर्गः।